अथाष्टषष्टितमः सर्गः। कुम्भकर्णम् हतम् दृष्ट्वा राघवेण महात्मना राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन्। राजन्स कालसङ्काशः संयुक्तः कालकर्मणा विद्राव्यवानरीम् सेनाम् भक्षयित्वा च वानरान् प्रतपित्वा मुहूर्तम् तु प्रशान्तो रामतेजसा कायेनार्धप्रविष्टेन समुद्रम् भीमदर्शनम् निकर्तनासा कर्णेन विक्षरद्रुधिरेण च रुद्ध्वा द्वारम् शरीरेण लङ्कायाः पर्वतोपमः। कुम्भकर्णस्तव भ्राता काकुत्स्थशरपीडितः अगण्डभूतो विवृतो दावदग्ध इव द्रुमः। श्रुत्वा विनिहतम् सङ्ख्ये कुम्भकर्णम् महाबलम् रावणः शोकसन्तप्तो मुमोह च पपात च। पितृव्यम् निहतम् श्रुत्वा देवान्तकनरान्तकौ त्रिशिराश्चातिकायश्च रुरुदुः शोकपीडिताः। भ्रातरम् निहतम् श्रुत्वा रामेणाक्लिष्टकर्मणा महोदरमहापार्श्वौ शोकाक्रान्तौ बभूवतुः। ततः कृच्छ्रात् समासाद्य संज्ञाम् राक्षसपुङ्गवः कुम्भकर्णवधाद्दीनो विललापाकुलेन्द्रियः। हा वीररिपुदर्पघ्न कुम्भकर्ण त्वम् माम् विहाय वैदैवाद्यातोऽसि यमसादनम् मम शल्यमनुद्धृत्य बान्धवानाम् महाबल। शत्रुसैन्यम् प्रताप्यैकः क्व माम् सन्त्यज्य गच्छसि इदानीम् खल्वहम् नास्मि यस्य मे पतितो भुजः। दक्षिणोऽयम् समाश्रित्य न बिभेमि सुरासुरात् कथमेवम् विधो वीरो देवदानवदर्पः। कालाग्निप्रतिमोह्यद्य राघवेण रणे हतः यस्य ते वज्रनिष्पेषो न कुर्याद्व्यसनम् सदा स कथम् रामबाणार्तः प्रसुप्तोऽसि महीतले। एते देवगणाः सार्धमृषिभिर्गगने स्थिताः निहतम् त्वाम् रणे दृष्ट्वा निनदन्ति प्रहर्षिताः। ध्रुवमद्यैव सम्भ्रष्टा लब्धलक्षाः प्लवङ्गमाः आरोक्ष्यन्तीह दुर्गाणि लङ्काद्वाराणि सर्वशः। राज्येन नास्ति मे कार्यम् किम् करिष्यामि सीतया कुम्भकर्णविहीनस्य जीवितेनास्ति मे मतिः। यद्यहम् भ्रातृहन्तारम् न हन्मि युधि राघवम् ननु मे मरणम् श्रेयो न चेदम् व्यर्थजीवितम्। अद्यैव तम् गमिष्यामि देशम् यत्रानुजो मम न हि भ्रातॄन् समुत्सृज्य क्षणम् जीवितुमुत्सहे। देवा हि माम् हसिष्यन्ति दृष्ट्वा पूर्वापकारिणम् कथमिन्द्रम् जयिष्यामि कुम्भकर्णहते त्वयि तदिदम् मामनुप्राप्तम् विभीषणवचः शुभम्। यदज्ञानान्मया तस्य न गृहीतम् महात्मनः विभीषणवचस्तावत् कुम्भकर्णप्रहस्तयोः विनाशोऽयम् समुत्पन्नो माम् व्रीडयति दारुणः। तस्यायम् कर्मणः प्राप्तो विपाको मम शोकदः यन्मया धार्मिकः श्रीमान् स निरस्तो विभीषणः इति बहुविधमाकुलान्तरात्मा कृपणमतीव विलप्य कुम्भकर्णम् न्यपतदपि दशाननो भृशार्तस्तमनुजमिन्दरिपुम् हतम् विदित्वा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 68तमः सर्गः।